हरि ओम् श्रूयते। महोदय श्रूयते वा अरुषा महोदय? हरि ओम्। मङ्गलं चर्तुं कुर्मः। ॐ विश्वं देवसवितर्तुरितानि परासुव यद्भद्रं तन्न आसुव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् रौद्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहरदिगम् तोष्टुयमानोऽप्य गुणो विभर्विजयते तराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकाध्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायत्वदृभ्यो नमर्षिभ्यो मनुभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र त्रयोविंशः पाठः गतपाठः प्रवृत्तः। तस्मिन् त्रयोविंशे पाठे सर्वादौ वयं सूत्रं पठितवन्तः। आतोनुपसर्गे कः इति तस्य अर्थः च दृष्टः यत् आदन्तात् धातोः अनुपसर्गात् कर्मणि उपपदे कः स्यात् न अण् नाम क इति प्रत्ययः भवति, अण् इति प्रत्ययः तु न भवति। कर्मण्यण् इत्यनेन यः प्राप्तः भवति सः। ततः गां ददाति इति गोदः इति रूपं साधितम्। अतो लोपः आतो लोपः इत्यस्य प्रवृत्त्या तत्र धातोः आकारस्य लोपः अपि अत्र स्मारितः। ततः पार्ष्णिं त्रायते इत्यर्थे पार्ष्णित्रम् इति रूपं साधितं। पार्ष्णि इति उपपदे तैं पालने इति धातोः इदं रूपम् अस्माभिः साधितम्। अनुपसर्गे इति कुतः उक्तम् इति चेत् धातोः यदि उपसर्गः पूर्वं प्रयुक्तः वर्तते तर्हि तु कप्रत्ययः न तदा तु अण एव भवति। अतः कां सन्ददाति इति गोसन्दायः इत्येव भवति। अन्यथा गो सन्दः इति भवति स्म गोदः इतिवत् यदि अनुपसर्गे इति ग्रहणं न क्रियेत। अतः अनुपसर्गे इत्यस्य ग्रहणं कृतम्। ततः वार्तिकमत्र पठितं कविदौ सर्वत्र सम्प्रसारणिभ्यः डप् प्रत्ययः भवति इति वार्तिकं पठितं। तत्र नाम कप्रत्ययस्य विधाने सर्वत्र नाम उपसर्गत्वे अनुपसर्गत्वे वा तत्र सम्प्रसारणिनः सन्ति ये धातवः तेभ्यः डप् प्रत्ययः वक्तव्यः। अतः ब्रह्म जिनाति इति ब्रह्मज्ञः ब्रह्मज्यः इति उदाहरणं साधितम्। अपि च सर्वत्र ग्रहणं वार्तिके किमर्थं कृतं तस्यापि प्रयोजनम् उक्तं। सर्वत्र ग्रहणात् आतश्चोपसर्गे नाम आकारान्तः धातुः अस्ति चेदपि तत्र उपसर्गप्रयोगः कृतः अस्ति चेदपि तत्र डप् प्रत्ययः भवति। अतः
आहवः प्रह्वः इति रूपद्वयं सिद्धं भवति। ततः परं सुपिस्थः इति सूत्रम् अस्माभिः पठितम्। अत्र काचित् योगविभागचर्चा जाता। द्वाभ्यां नैव सुपिति योगो विभज्यते नाम एकं सूत्रं सुपि इति कृतम् अपि च अपरं सूत्रं स्थः इति कृतं सुपिस्थः। ततः उक्तं यत् सुप्युपपदे आदन्तात् कः स्यात् इति प्रथमस्य सूत्रस्य अर्थः कृतः। ततः द्वाभ्यां पिबति इति द्विपः इति एकम् उदाहरणं साधितं। किञ्च समे तिष्ठति इति समस्थः, विषमे तिष्ठति इति विषमस्थः इति उदाहरणं द्वयम् इतोपि साधितं। पश्चात् स्थः इति सूत्रं यत् कृतं तस्य अर्थः उक्तः सुपि तिष्ठतेः कः स्यात्। तर्हि सुप्युपपदे तिष्ठतेः कप्रत्ययः तु सुपि इति प्रथमेन एव सूत्रेण सिद्धः भवति इति चेत् किमर्थं योगविभागं कृत्वा अ, सूत्रान्तरकल्पनम् इति चेत् तत्र उक्तम् आरम्भसामर्थ्यात् भावे नाम कृतप्रकरणम् इदं कर्तरि कृत् इत्युक्तं वर्तते कृतः कर्तृर्थे भवन्ति इति। परन्तु प्रकृते क्वचित् सुप्युपपदे सति स्थाधातोः भावे अपि कप्रत्ययः इष्टः तस्य भावार्थकस्य कप्रत्ययस्य विधानाय अत्र योगविभागः क्रियते सूत्रान्तरं कल्प्यते। अत एव उच्यते खलु योगविभागः इष्टसिद्ध्यर्थपरकः इति। अतः आखूनाम् उत्थानम् आखूत्सः इति तत्र रूपं सिद्धं भवति यत्र च अस्माभिः विस्तरेण विचारः कृतः। आम्, मन्यः एतावान् विषयः गते पाठे प्रवृत्तः अभूत्। त्रयोविंशः एषः पाठः अस्माकं क्रमे प्रवृत्तः आसीत्। अधुना तावत् अस्मत्क्रमे चतुर्विंशः पाठः आरब्धः भवति। तत्र अग्रिमं सूत्रम् अधुना पठ्यते। अग्रे सूत्रं भवति पृष्ठोऽग्रगामिनि इति। अत्र सूत्रस्य पदच्छेदं यदि पश्यामः वयं तर्हि पृष्ठः इति प्रथमाविभक्तेः एकवचनान्तं रूपं भवति। अग्रगामिनि इति सप्तम्यन्तं सप्तमी विभक्तेः एकवचनान्तं भवति। अग्रे गच्छति इति अग्रगामि सुप्यजातोणिनिस्ताच्छील्ये इत्यनेन णिनि प्रत्ययान्तम् इदं पदं भवति अग्रगामिन् इति। तर्हि अग्रे गच्छति इति अग्रगामिन् तस्मिन् अग्रगामिनि एषा परनिमित्तसप्तमी नास्ति, विषयसप्तमी एव अस्ति। धातोः प्रत्ययः परश्च एते अधिकाराः अत्र सम्बध्यन्ते। अ, एषः पृष्ठशब्दः वस्तुतः निपात्यते। पश्यन्तु अत्र व्याख्यातारं पश्यन्तु। प्रपूर्वात् स्थाधातोः आतश्चोपसर्गे इति कप्रत्यये आतो आतो लोपे प्रस्थशब्दः सिद्धः भवति। केन आतश्चोपसर्गे इत्यनेन सः अग्रगामिनि वाच्ये अग्रे गच्छति इति अग्रगामी
तस्मिन् अग्रगामिनि कृतशत्वः निपात्यते इति। नाम तस्य षत्वसहितस्य पृष्ठशब्दस्य अत्र निपातनं क्रियते। सिद्धप्रक्रियस्य निर्देशः निपातनम् इति अस्माभिः पुनः पुनः श्रुतं स्यादेव पूर्वम्। कुतः यस्य षत्वस्य निपातनस्य अपेक्षा जाता इति चेत् इणकवर्गाभ्यां परत्वाभावात् षत्वस्य न प्राप्ति। प्रस्थ इत्यत्र सकारः तत्र आदेशभूतः आदेशप्रत्यययोः इति खलु उच्यते। दृष्टाधातौ मूर्धन्यस्य शकारस्य सत्वं खलु विधीयते धात्वादेः शस्सः इत्यनेन। अतः आदेशभूतः एषः सकारः जायते। तत्तु लब्धं, परन्तु तादृशः आदेशभूतः सकारः इणकुभ्यामपि परे अपेक्षितः खलु। सः अत्र न सम्भवति। अत्र तु सकारात् पूर्वम् अकारः अस्ति। अकारः च इणकुभ्यां बहिर्भूतः। अतः प्रकृते षत्वनिपातनार्थम् एष शब्दः अत्र पठितः। यद्यपि कप्रत्ययः तु आतश्चोपसर्गे इत्यनेन एव सिद्धः। अतः एतदर्थं सूत्रस्य अत्र प्रयोजनम् अवगन्तव्यम्। केवलस्य एकस्य शब्दस्य एव निपातनाय इदं सूत्रं प्रवृत्तं वर्तते, परन्तु विशिष्टे कस्मिंश्चित् अर्थे। हम्म। अग्रगामी सः पृष्ठः स्यात्। प्रतिष्ठते इति पृष्ठो गौः इति उच्यते। तस्य सरलार्थः उच्यते अग्रतो गच्छति इत्यर्थः। हम्म। अग्रे गच्छति उपसर्ग कारणात् एषः अर्थः लभ्यते। इति उपसर्गद्वारा एषः अर्थः लभ्यते। अग्रतः गच्छति। गवां समूहे कश्चन तादृशः गौः भवति खलु यः अग्रे चलति। अन्ये गावः तम् अग्रे अग्रगामिनम् अथवा पुरोगामिनं गाम् अनुसरन्ति। अतः तादृशः गौः पृष्ठः इति उच्यते। हम्म। यः तु अग्रे न गच्छति, अग्रगामिनं दृष्ट्वा तस्य पृष्ठे अथवा ततोपि पृष्ठे अथवा मध्ये क्वचित् समूहे चलति, सः तु प्रस्थः एव भवति। अत एव तत्र प्रत्युदाहरति अग्र इति किं प्रस्थः। अग्र इति किमर्थम् उक्तम्? अग्र इति एतदर्थम् उक्तं यः अग्रगामी नास्ति तस्य नाम अग्रगामिनी इति पदं किमर्थम् उक्तम् इति प्रश्नस्य अभिप्रायः अस्ति। अग्रगामिनी एतदर्थमेव उक्तं यः गौः अग्रगामी नास्ति सः गौः तत्र पृष्ठः न भवति, प्रस्थः एव भवति। तत्र षत्वं न भवति इति अभिप्रायः। स्पष्टं वा महोदय? आचार्य अत्र पृष्ठ नाम किं नाम अग्रे गच्छति इत्येव अर्थः वा पृष्ठ इत्यनेन? आमामाम्, पुरतः अग्रे गच्छति यः सः गौः। पर यः कोऽपि नाम गच्छति सः न, गौः एव अपेक्षितः। ओ गौरेव भवेत् खलु। आ, गौरेव अपेक्षितः। नाम स्था धातुः वर्तते प्र इत्युपसर्गबलात् अग्रे गमनम् इत्यर्थः लभ्यते इति। इति आम् आचार्य। तदेव व्याख्याता अपि कथयति अत्र पश्यतु। अग्रे गच्छति इत्यर्थः उपसर्गवशात् इति। हम्म। तदेव यदि गोरर्थे एव एषः प्रयोगः न स्यात् तर्हि विशेषेण अत्र नाम गोशब्दस्य ग्रहणं न करोति स्म उदाहरणदानसमये। सामान्येन हम्म, कथयति स्म यः अग्रे गच्छति सः पृष्ठः भवति।
परन्तु एकवारं कोशमपि पश्यन्नस्मि। सुपिस्थ पृष्ठोग्रगामि दिशत्वम् अग्रगामी इत्यर्थः। आदिष्टवर्त्मा मुनिभिः स गच्छंस्तपसां वरः विरराजरथपृष्ठैर्बालखिल्यै बालाखिल्यमांशुमान् रघुवंशे भी प्रयोग अस्ति एकक्षणम्। अमरकोशः द्रष्टव्यः। अमरकोश शब्दकल्पद्रुमं दृष्ट्वा तु भासते यत् गोः भिन्नार्थे अपि एषः शब्दः प्रयुक्तः अस्ति वा इति। एकक्षणम्। तत्र अस्ति पुरोगाग्रेसरपृष्ठाग्रतस्सर पुरःसराः पुरोगमः पुरोगामी मन्दगामी तु मन्थरः। पुरोगः अग्रेसरः पृष्ठः अग्रतः सरः अग्रतः सरः पुरःसरः पुरोगमः पुरोगामी एते शब्दाः वर्तन्ते। अतः न तथा नास्ति। गोः एव अर्थे नास्ति इति अहम् अमरकोशं शब्दकल्पद्रुमं च दृष्ट्वा जानन्नस्मि। एकवारं काशिकामपि पश्यामि क्षणम्। यः कोऽपि तर्हि अग्रे गच्छति सः पृष्ठः भवितुम् अर्हति। हाँ वस्तुतः सम्यगेव यतोहि एतत् पश्य पृष्ठ इति निवार्तेन एतेनापि अश्वस्य ग्रहणं कृतम् अस्ति। पृष्ठः अश्वः घृतो गच्छति इति अस्तु तत्सर्वमस्ति। हाँ परन्तु अत्र विचार्यः विषयः एषः अस्ति। यदि केवले गवि अग्रगामिन्येव पृष्ठशब्दप्रयोगः विवक्षितः अभविष्यत् तर्हि विशेषण सूत्रकारः अपि अत्र सूत्रं तथा रचयति स्म खलु। हम्म। पृष्ठोऽग्रगामिनि गवि एवं सूत्रं करोति स्म। गवि नाम अग्रगामी यः गवुः तस्मिन् अग्रगामिनि गविरेव गवि एव पृष्ठशब्दः प्रयुज्यते इति। हम्म। परन्तु तथा न उक्तवान् सः। अतः यद्यपि तथा अपि क्वचित् भवति तत् स्थलं बहुविधं बहूनि स्थलानि आगमिष्यन्ति अग्रे। तत्र व्याख्यात्रा कस्मिन् अर्थे सः शब्दः प्रयुक्तः भवति इति स्पष्टतया न क्षन्तव्य सूत्रकारेण स्पष्टतया न उक्तं भवति। तर्हि तत्र हम्म। व्याख्यानेन निश्चीयते अयं शब्दः अस्मिन् एव अर्थे अस्ति लोकप्रसिद्धित्वात् अथवा वाङ्मये तथा प्रयोगदर्शनात् इत्यादिकम्। अस्ते हम्म। तु केचन विषयाः व्याख्यानबलेन निश्चीयन्ते। परन्तु यावत् अहमत्र कल्पद्रुमं वाचस्पत्यम् अमरकोशं च दृष्टवान् तावत् तत्र यः कोऽपि वा भवतु अग्रगामी सः पृष्ठः भवितुमर्हति हम्म। इति हम्म। सद्यः भवतु पश्चात् वाङ्मयप्रयोगः इतोपि अन्वेष्टव्यः। हम्म। सम्यक् अस्तु इदानीं तर्हि अग्रिमसूत्रं प्रति गच्छामः। आचार्य। अस्तु अग्रे सूत्रमस्ति अम्बाम्बगो भूमि सव्यापद्वित्रिकुशे कुशं पङ्गुमञ्जि पुञ्जि परमे बर्हिरतिव्यग्निभ्यस्तः इति। अस्मिन् सूत्रे तु एकमेव पदं भवति। तच्च पदं पञ्चमी विभक्तेः बहुवचनान्तं भवति। न न एकमिदं द्वितीयं च स्थः पदद्वयं भवति। आष्टमिकम् इदं सूत्रं तत्र षत्वप्रकरणस्थं वर्तते। अस्य वयं यदि पदच्छेदं नाम पदच्छेदस्तु दृष्टः इदानीं विग्रहं पश्यामः। अम्बश्च आम्बश्च अम्बाम्ब आम्बश्च गौश्च गो शब्दः अस्ति भूमिश्च ततः सव्यश्च अपश्च अप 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 अकारान्त
द्विश्च त्रिश्च कुशे च। अत्र पाठभेदोऽपि दृश्यते क्वचित्। अत्र सव्ये इति एकारान्ततया अपि पाठः दृश्यते, प्रायः तदेव कथयन्नस्ति वा, सत्यं पश्यतु। सव्येप इति क्वचित् पाठः अस्ति, भवतु पश्यामः। द्विश्च त्रिश्च कुशे च एकारान्ततया एषः शब्दः निर्दिष्टः दृश्यते। कुश्च, शङ्कुश्च, अङ्गुश्च, मञ्जिश्च, पुञ्जिश्च, परमे च। अत्रापि एकारान्तता अस्ति, परमे च। बर्हिश्च, दिवि च, इकारान्ततया अत्र निर्देशः अस्ति, दिवि च। अग्निश्च। हम्म, एतेषाम् इतरेतरयोगद्वन्द्वः अत्र अस्ति। अतः अम्बाम्ब गोभूमि सव्याप द्वित्रिकुशे कुशङ्क्वङ्गु मञ्जि पुञ्जि परमे बर्हिर्दिव्यग्नयः तेभ्यः। अम्बाम्ब गोभूमि सव्याप द्वित्रिकुशे कुशङ्क्वङ्गु मञ्जि पुञ्जि परमे बर्हिर्दिव्यग्निभ्यः स्थः। स्थः इति नाम एषु उपपदेषु सत्सु स्थः धातोः षत्वं भवति इति षष्ठ्यर्थ षष्ठ्ये षष्ठ्यन्तम् इदं पदं भवति। प्रकृते तदेव इण्कोः तत्र गन्तव्यम् इदानीम्। अष्टमाध्यायस्य बुद्धिः करणीया। इणुकोः इति अनुवर्तते, अपदान्तस्य मूर्धन्यः इति च अनुवर्तते। ततः सहे साडसः इति सूत्रात् सः इत्यपि अनुवर्तते। समीचीनम्। किं कथयति? स्थः इति कप्रत्ययान्तस्य अनुकरणम्। ओ तथा वा, सम्यक् सम्यक्। षष्ठ्यन्तं साक्षात् नास्ति एतत्, परन्तु अर्थः षष्ठ्याः एव अस्ति। कुत्र स्थः इति यत् अपरं पदम् अत्र अस्ति। अ, षष्ठ्यर्थे प्रथमा एषा भवति। नाम स्थ इति धातोः कप्रत्ययः अस्माभिः दृष्टः खलु बहुषु अव्ययेषु सत्सु। सुपि स्थः इति अस्ति, आतोनुपसर्गे आतश्चोपसर्गे च इति च दृष्टम्। अतः एवं रीत्या अस्माभिः तादृशः कप्रत्ययान्तः स्थशब्दः अत्र अवगन्तव्यः। किञ्च षष्ठस्य प्रथमा नाम व्यत्ययेन भवति। अ, विभक्तिः काचित् भिन्ना भवति, परन्तु अर्थः कश्चन भिन्नः भवति। तदर्थमपि सा व्यवस्था वस्तुतः वेदे भवति। तदर्थं व्यत्ययो बहुलम् इत्युक्तं वर्तते। अतः यथा बहुलस्य केचन प्रकाराः उक्ताः वर्तन्ते, तद्वत् व्यत्ययस्यापि केचन प्रकाराः उक्ताः वर्तन्ते। तेषु तदेव विभक्तेः परिवर्तनम् अपि भवति। नाम विभक्तिः काचिदन्या भवति, परन्तु अर्थः कश्चन भिन्नः भवति। अतः तत्र षष्ठ्यर्थे एषा प्रथमा अस्ति इति अस्माभिः तत्र उच्यते। अर्थः षष्ठ्याः नाम स्थ इति एतस्य यः सकारः अस्ति, तस्य सकारस्य स्थाने षकारः भवति इति अर्थः भवति। तदेव अग्रे उक्तम्, एभ्यः स्थस्य सस्य। नाम एतानि यानि उपपदानि अथवा ये शब्दाः प्रथमे पदे अत्र सूत्रस्य प्रथमे पदे परिगणिताः, तेभ्यः परतः यदा स्था इति धातुः भवति, तत्र कप्रत्ययान्तः स्थ इति धातुः भवति। नाम स्थ इति अ, कृदन्तं रूपं यद् भवति, तदा सस्य स्थाने षकारादेशः भवति इति सूत्रस्य अर्थः भवति। इदानीं अस्य क्रमशः उदाहरणानि उपस्थाप्यमानानि वर्तन्ते। यद्यपि अहं चिन्तयामि सत्यम् अत्र सर्वाणि उदाहरणानि न चर्चितानि सन्ति, परन्तु वयं सर्वाणि उदाहरणानि पश्यामः।
उदाहरणानि व्याख्यात्र तु प्रदत्तानि वर्तन्ते, यद्यपि क्लेशः नास्ति। उदाहरणानि एकमेकं पदम् उत्थापयन्तः भवन्तु, ष्ठ ष्ठ इति योजयन्तः भवन्तु, उदाहरणानि सिद्धानि। परन्तु तत्र किञ्चित् अर्थविचारमपि कुर्मः यावत् सम्भवम्। एषः तु साक्षात् द्वि इति शब्दं प्रति गतवान्, परन्तु पश्यन्तु, द्वि इति तु बहु अग्रे अस्ति। ततः पूर्वं बाधयः सन्ति खलु, साक्षात् द्वि इति उत्थाप्य द्विष्ठः, इति उत्थाप्य त्रिष्ठः। नाम लोके प्रसिद्धः प्रयोगः अस्ति येषां शब्दानां, ये व्यावहारिकाः वर्तन्ते, तानेव स्वीकृत्य अत्र उपस्थापितवान् अस्ति। तर्हि अन्येपि शब्दाः उपस्थापनीयाः खलु। काशिकाकारः तथा न करोति। काशिकाकारः तु सर्वम् अपि उदाहरति। अस्तु, भवतु नाम। तर्हि प्रथमः शब्दः भवति अत्र अम्ब इति, एवं खलु। तर्हि अम्बष्ठः इति खलु। तर्हि अम्ब, अम्बे न अम्ब, अम्बष्ठ, अम्ब कीदृशः शब्दः स्यात्? अम्ब इत्यत्र तु वस्तुतः आकारान्तः शब्दः भवति खलु, अम्बा। तस्य सम्बोधने भवति किम्? अ, अम्ब, अम्, अम्बार्थनद्योः ह्रस्वः इति ह्रस्वः भवति खलु। तर्हि अ, अम्बष्ठः इति, अम्ब इति शब्दः कीदृशः? एकक्ष काशिकां पश्यामि। अ, ततः पूर्वं व्याख्यातारमपि पश्यामः। एतेन किमपि विवरणमुदाहरणं दत्तम् अस्ति वा? अम्बष्ठः इति किं नोट् अस्ति? एकक्षणम्। बष्ठ इत्यादि निवारणं फलम् इत्यादि अस्ति एतत् अस्ति। एतेषु कतिपयेषु इणकवर्गाभ्यां परत्वाभावात् षत्वस्य न प्राप्तिः, कतिपयेषु सात्वदाद्विनिषेधप्राप्तिः अग्रेपि दृष्टिः द्वाभ्यां पूर्वपदलुक्। एकक्षणम्, अग्रे किं कथयति? अग्निष्ठः कप्रत्यान्तस्य भूमिः तुन्दशोभसुपुस्तकम्। अस्तु, एतत् अग्रे गतम्। तत्त्वोधिकारः किमपि उक्तवान्? एकक्षणम्। अप्रत्ययं दुष्टः किमपि न, एषोऽपि साक्षात् उदाहरणानि। एवम् अम्बष्ठ गोष्ठभूमिष्ठ इति उक्त्वा अग्रे किं कथयति? नैव किमपि विग्रहः कथं करणीयः, अम्बशब्दः कीदृशः अस्ति किमपि नोक्तम्। एकक्षणं काशिकां गच्छामि। वाम्बगो, एकक्षणम्, अत्र गच्छामि। अत्र पश्य, अम्बष्ठ आम्बष्ठ। अस्तु, व्याख्यानं पश्यामः, न्यासः तु नास्ति। अम्बे तिष्ठति, यस्, अम्बे तिष्ठति इति अम्बष्ठः। एकक्षणं, सुपितलिकप्रदेयः। अस्तु, तर्हि एकवारं कोशः द्रष्टव्यः, यत् अम्ब इति अकारान्तः शब्दः कस्मिन् अर्थे। क्षणम्, अम्ब अस्ति अस्ति, अम्ब इति शब्दः अस्ति गतौ। अ, अम्बत् इति कश्चन धातुरेव अस्ति, अम्ब गतौ। ओष्ठ्यवर्गशे, ओष्ठ्यवर्गशेषः प्रकारः अस्ति, दुर्गादास। ततः तर्हि अम्ब, तर्हि अस्तु, अर्थः अस्माभिः स्वयं निर्मातव्यः। तर्हि अम्बरम्, अम्बरशब्दः साध्यते खलु, सः कथं साध्यते? ततः गृहीतुं शक्यते। एकक्षणम्, अबिशब्दे, अबिधातुः अस्ति शब्दार्थकः, इदित् मुमागमः भवति भावे घञ्। अम्बः शब्दः, अस्तु, लब्धं लब्धम्। अम्बः इति शब्दः भवति, अम्ब इति धातोः घञ् प्रत्यये सति अम्ब शब्दः सिद्धः भवति। ततः तत्र अम्बर शब्दस्य व्युत्पत्तिः क्रियते। अम्बे, अम्बः शब्दः तं शब्दं राति, अर्थात् आदत्ते, नाम उत्पादयति अथवा ददाति, तत् अम्बरम् इति भवति। तस्य आकाशम् इत्यपि अर्थः भवति, वस्त्रम् इत्यपि अर्थः भवति। अत एव पीतानि अम्बराणि यस्य सः पीताम्बर इत्युच्यते। भवतु, सम्यक्। तर्हि अस्तु, एतस्य तु उदाहरणविषये किञ्चित् ज्ञातम्। इदानीम् एतत् किम् अस्ति? आम्बष्ठः।
तर्हि अम्बसम्बद्धं यद् भवति तद् आम्ब इति वक्तुं भवितुमर्हति एव तद्धित् प्रत्ययं योजयित्वा। तथापि पृथक्तया आम्बशब्दः कश्चन प्रयुक्तः अस्ति वा इति एकवारं कोशः द्रष्टव्यः निश्चयेन। आम्ब आम्ब न, पृथक्तया नास्ति। कल्पद्रुमे अपि अवाचस्पत्ये अपि पृथक्तया तु न स्यात्, यतोहि आम्बष्ठशब्दः तु दत्तः अस्ति। अ, अम्बष्ठापत्ये अम्बष्ठ्यस्त्र न न, विशेषेण विवरणं किमपि नास्ति। तर्हि अस्तु, सद्यः वयं तर्हि कल्पनां कुर्मः। नाम अम्बस्य इदम् अथवा अम्बसम्बद्धं यत् किमपि अस्ति तद् आम्बं भवितुमर्हति। तस्मिन् आम्बे तिष्ठति यः सः आम्बष्ठः, किमपि नास्ति अत्रापि। कप्रत्ययः तु सुपिस्थः इत्यनेन सिद्ध्यति एव। अम्बष्ठः इत्यत्रापि पश्यन्तु, उक्तवान् एव साक्षात् इत्यत्रापि अत्रापि हनि आम्बष्ठ इति। तर्हि अत्र अम्बाम्बगोभूमि इत्यनेन तु षत्वमेव करणीयमस्ति इत्येव विशेषः। सम्यक्। तर्हि अम्बाम्ब गो, हा एतत् पश्यतु, गोष्ठः इति। तर्हि गवी तिष्ठति इति गोष्ठः। गोष्ठ यत्र गावः बध्यन्ते खलु, तादृशप्रकोष्ठविशेषः गोष्ठः इत्युच्यते। गवां निवासस्थाने, अतः एवं खलु। अतः गवि तिष्ठति। यद्यपि गो शब्द से बहवः अर्थाः भवन्ति। इन्द्रियं, भूमिः, क्षीरदात्री गौः। अतः गवि यत् नाम अत्र गवि तिष्ठति, गवि नाम साक्षात् अर्थः स्वीकृतः, नाम प्रकोष्ठार्थः यदि न स्वीकृतः तर्हि गोः मध्ये यद्यत् तिष्ठति तदपि भवितुमर्हति खलु। परन्तु तत्र विग्रहः दृश्यते कोशेषु, गावः तिष्ठन्ति इत्यर्थे, इत्यत्र घञर्थे कः, नाम कप्रत्यय घञर्थे वर्तते। घञ् च अ, अधिकरणार्थेऽपि भवति क्वचित्। करणाधिकरणयोश्च प्रायः इति स्मरन्नस्मि। अतः वस्तुतः अत्र विग्रहः गवि तिष्ठति इति न कुर्मः, गावः तिष्ठन्ति इति विग्रहः करणीयः। अतः घञर्थे कप्रत्ययः अत्र कल्प्यते। तद् तद्भवति घञर्थे कप्रत्ययः सम्भवति, यतोहि पूर्वं सिद्धान्तः बहुभिः श्रुतः स्यादेव यत् कृत्यलुटो बहुलमेतस्य कृतो बहुलमिति वक्तव्यमिति भाष्यकारस्य इष्टिः। सम्यक्। अतः गवां स्थानम् एव, गवां स्थानं नाम गौः यत्र भवन्ति तिष्ठन्ति अथवा तेषां यः प्रकोष्ठः भवति तस्मिन् अर्थे एव गोष्ठशब्दः अत्र कथनीयः। ओह, अत्रापि अस्ति घञर्थे कविधानम् इत्यधिकरणे कप्रत्ययः। अच्छा अच्छा, सम्यक्। एतेनैव एतद् वार्तिकम् अस्ति, एतेनैव अधिकरणे कप्रत्ययः भवति। हा, सम्यक्। अग्रे कथयति भूमिष्ठादौ सुपिस्थः। सम्यक्। नाम तत्र तु सुपिस्थः इत्यनेनैव कप्रत्ययः भविष्यति। हा, तर्हि भूमौ तिष्ठति इति भूमिष्ठः। अत्र षत्वं कर्तुं, हा सत्यं सत्यम् उक्तं खलु किम्, सर्वत्र आदेशप्रत्ययोः इत्यनेन अप्राप्तस्य षत्वस्य विषयः एव न उच्यते, सात् पदाद्योः इत्यपि द्रष्टव्यम्। तेन इति उभाभ्यामपि सूत्राभ्याम् अप्राप्तं षत्वं षत्वार्थम् अत्र एतत् सूत्रे निपातिताः वर्तन्ते शब्दाः। अथवा क्षन्तव्यं, निपातनं नास्ति, षत्वं विहितं वर्तते। तत् भूमौ तिष्ठति इति भूमिष्ठः। समीचीनम्। अत्र पश्यन्तु, सव्ये तिष्ठति इति सव्येष्ठः। सव्य अपसव्यस्य अर्थः ज्ञायते खलु। तत्र सव्यशब्दः वामार्थे प्रयुज्यते, अपसव्यशब्दः तस्य विपरीतार्थे प्रयुज्यते, दक्षिणार्थे प्रयुज्यते। श्राद्धकर्माणौ एतस्य शब्दस्य तत्र प्रयोगः श्रूयते। तर्हि सव्ये तिष्ठति इति सव्येष्ठः। अत्र
सप्तम्याः अलुक् भवति, अतः एव तत्त्वबोधिनी पदमञ्जरीकारः तम् अलुकं स्मारयति, हलदन्तात् सप्तम्याः इत्यलुकु इति कथयति। सम्यक्। ततः अत्र कश्चन सिद्धान्तः अपि चर्चितः अस्ति, अस्तु भवतु नाम, तत्र तु सद्यः वयं न गच्छामः। अग्रिमः शब्दः कः अस्ति? आपा। हम्म, आप उपपूर्वकात् स्थाधातोः कप् प्रत्ययः सति अपष्ठः इति रूपं सिद्धं भवति। तर्हि अत्रापि इण उभ्यां परतः नास्ति स्थातः, तत्र रूपं सिद्धं भवति अपष्ठः। अप अत्र उपसर्गः एव अस्ति प्रायः, अप उपसर्गपूर्वात् स्थाधातोः कप् प्रत्ययः सति अपष्ठः इति षत्वे च सति। अपष्ठशब्दः कस्मिंश्चित् विशिष्टे अर्थे उक्तः वा कोशं पश्यामि। अपष्ठ अस्ति अस्ति। हम्म। निर्दोषः, शोभनः, विपरीतः, प्रतिकूलः, विरुद्धः, एतादृशाः अर्थाः अस्य दृश्यन्ते। अस्तु, अग्रिमः कः अस्ति शब्दः? द्वि। हम्म। तर्हि द्वयोः तिष्ठति इति दुष्टः, नाम एकत्रापि तिष्ठति अपरत्रापि तिष्ठति, पक्षद्वयेपि यः तिष्ठति सः द्विष्ठः। अस्य विषये एतदुदाहरणं कौमुदीकारेण एकं दत्तम् अस्ति तावदेव। हम्म। तत् प्रकृतसूत्रेण षत्वं भवति, दुष्टः इति सिद्धं भवति। त्रिषु तिष्ठति इति त्रिष्ठः, नाम स्थलत्रये अथवा पक्षत्रयेपि यः तिष्ठति स त्रिष्ठः। समीचीनं। ततः अग्रे अस्ति कुशे। हम्म। कुशे तिष्ठति, कुशेष्ठः एवं खलु रूपं भविष्यति। इति न दत्तं वा? नैव, एतदेव न दत्तमस्तु। तर्हि कुशशब्दः तु प्रसिद्धः अस्ति एव खलु। स्वनामख्याते तृणे उषा इति आकारान्ततया अपि उच्यते प्रायः, उषः इत्यपि उच्यते। यस्य पर्यायशब्दः दर्भः इति भवति, दर्भपवित्रपाणिः आचार्यः। श्रूयते खलु भाष्ये। अतः कुशशब्दः सः, अतः कुशे तिष्ठति इति कुशेष्ठः। अत्रापि सप्तम्याः अलुक् अवगन्तव्यः। ततः केवलं कु इति अस्ति। कु नाम कुत्सिते तिष्ठति अथवा कुत्सितः सन् तिष्ठति सः कुष्ठः। कश्चन रोगविशेषः अपि भवति शरीरे, चर्मरोगविशेषः भवति कुष्ठः, अत्रापि षत्वं प्रकृतसूत्रेण। ततः शङ्कौ तिष्ठति इति शङ्कुष्ठः। शङ्कु इति कश्चन आकृतिविशेषः। ततः अङ्गु, अङ्गौ तिष्ठति इति अङ्गुष्ठः। पश्यन्तु, तर्हि अङ्गु किं स्यात्? पश्यन्तु, अङ्गुष्ठः तु प्रसिद्धः अस्ति, परन्तु अङ्गु न चिन्तितः अद्यावधि। अङ्गुः, अङ्गुभोः पाणेः नामान्तरम् अस्ति, पाणौ हस्ते अङ्गुष्ठ, नाम हस्तस्य नामान्तरेषु अङ्गुशब्दः दृश्यमानः अस्ति। एकवारम् अन्यकोशमपि पश्यामि। अङ्गु अङ्गु, ततः एव वस्तुतः अङ्गुलि इति शब्दः अपि सिद्धः भवति खलु। एकवारम् अङ्गु अङ्गु, अङ्गुलि अङ्गुलि इति पश्यामः, तथा ज्ञायते। अङ्गुल अङ्गुल, भाषा, अस्तु। क्वचित् दृश्यमानम् अस्ति, क्वचित् तस्य हस्तः इत्यपि अर्थः वाचस्पत्ये क्वचित् दृश्यमानः अस्ति। अङ्गौ तिष्ठति इति अङ्गुष्ठः, यद्यपि पञ्चसु अङ्गुलिषु आ, तत्र वस्तुतः कनिष्ठतमः इत्येव वक्तव्यः अस्ति। कनिष्ठिकायाः अपेक्षया अपि अङ्गुष्ठः कनिष्ठः भवति। अतः तस्सः अत्र एवं रीत्या व्युत्पाद्यते, अङ्गुष्ठः षत्वं भवति। मञ्जि इति अस्ति, मञ्जौ तिष्ठति इति मञ्जिष्ठः। मञ्जिष्ठशब्दः तु बहु प्रसिद्धः श्रुतः अस्ति, कः अर्थः स्यात्? मञ्जिष्ठः, मञ्जि, मञ्जिः इत्यस्य मञ्जरी लता, ओहो तथा वा? तर्हि लतायां तिष्ठति मञ्जिष्ठः। सम्यक्।
पुञ्जी पुञ्जौ तिष्ठति इति पुञ्जिष्ठः। तर्हि पुञ्जी शब्दस्य कः अर्थः? पुञ्जशब्दः तु दृश्यते अस्तु। पुञ्जिशब्दः अपि अस्ति। कः अर्थः? समूहः। ओ, तथा वा? समूहे तिष्ठति इति न, मञ्जिः नाम समूहः, तस्मिन् तिष्ठति इति मञ्जिष्ठः। ओ, न न, पुञ्जी पुञ्जी सोरि, पुञ्जी पुञ्जी शब्दस्य अर्थः समूहः इति। तर्हि पुञ्जिष्ठः। परमे तिष्ठति इति परमेष्ठः। परमशब्दस्य तु अर्थः अस्माभिः श्रुतः स्यात् एव। परमेष्ठ इति शब्दः विशेषेण कस्मिन् अर्थे अस्ति? परमे, चिदाकाशे, परमे अर्थात् चिदाकाशे सत्यलोके वा तिष्ठति यः सः परमेष्ठः भवति। चतुर्मुखे ब्रह्मणि नाम ब्रह्मणः नाम भवति किं? परमेष्ठः इति वाचस्पत्यं वदति। बर्हिः तु अग्निः भवति। बर्हौ तिष्ठति इति बर्हिष्ठः। दिवि तिष्ठति इति दिविष्ठः इति वक्तव्यं खलु। दिवि तिष्ठति इति दिविष्ठः। अत्रापि सप्तम्याः अलुक् वक्तव्यः, यतः दिव शब्दः भवति मूलतः। अग्नौ तिष्ठति इति अग्निष्ठः। एतानि उदाहरणानि अत्र अस्माभिः अवगन्तव्यानि। सम्यक्। एवं च प्रकृतम् आगच्छामः। तर्हि अग्रे कौमुद्यां किम् अस्ति इतोपि? हा, अस्तु। एतदुदाहरणस्य उदाहरणानि स्पष्टानि खलु महोदयाः? आमाचार्य स्पष्ट। अस्तु। अग्रे किम् उच्यते सिद्धान्ततया तत् पश्यामि। इतः ऊर्ध्वं कर्मणि सुपि इति द्वयमपि अनुवर्तते। इतः ऊर्ध्वं नाम सुपि स्थः इत्यत्र वयं स्मः। ततः अग्रे इति भावः। कर्मणि नाम कुतः आयाति? कर्मण्यण् इत्यतः आयाति। नाम इदानीं पुनः तृतीयाध्यायं प्रति गतः। अष्टमाध्यायस्य षत्वचर्चां कृत्वा पुनः तृतीयाध्यायं प्रविष्टः। इतः ऊर्ध्वं कर्मणि नाम कर्मण्यण् इत्यतः कर्मणि इति पदं, सुपिस्थः इत्यतः च सुपि इति द्वयमपि अनुवर्तते। अनयोः द्वयोः अपि अनुवृत्तिः भवति। तत्र अकर्मकेषु सुपीत्यस्य सम्बन्धः। एवं खलु? तत्र तत्र कर्मकेषु तत्र तत्र किमुक्तं? तत्र अकर्मकेषु। नाम अग्रे यानि यानि सूत्राणि आगमिष्यन्ति, तत्र ये ये धातवः पठिताः वर्तन्ते, तत्र अकर्मकधातवः ये सन्ति, तत्र सुपि इत्यस्य एव सम्बन्धः भविष्यति। कर्मणि एतस्य सम्बन्धः न भविष्यति। किमर्थम्? एतत् धातुः अकर्मकः अस्ति। अकर्मकधातोः तु कदापि तत्र उपपदं कर्मरूपं अ, सम्बन्धुमेव न शक्नोति, अथवा तस्य सम्बन्धः भवितुमेव नार्हति। अतः अग्रे अकर्मकेषु तु सुपि इत्यस्य एव सम्बन्धः भविष्यति, न तु कर्मणि इत्यस्यापि इति। हा, सकर्मकाः ये धातवः, तत्र तु सुपि एतस्यापि सम्बन्धः भविष्यति। सुपि नाम कस्मिंश्चित् सुबन्ते सति, सुबन्ते उपपदे सति यत्किमपि सुबन्तम् अपि तत्र भविष्यति। कर्मणः अपि सम्बन्धः तत्र भविष्यत्येव इति विवेकः अग्रे करणीयः भवद्भिः इति ग्रन्थकारः अलर्ट् कुर्वन्नस्ति अत्र। अस्तु, अग्रे पश्यामः। इदानीम् अग्रिमं सूत्रम् उपस्थापयति, कथयति। तुन्दशोकयोः परिमृजापनुदोः इत्यस्ति। तुन्दशोकयोः इति सप्तमी विभक्तेः द्विवचनान्तं भवति मान्याः। परिमृजापनुदोः इति च अ, तत्र वस्तुतः अस्ति षष्ठी, परन्तु पञ्चम्यर्थे एषा षष्ठी अस्ति। कथयति वा किमपि? तुन्दशोके तुन्दशोके तत्र एषां कथयति, परन्तु अस्ति तथैव, पश्यन्तु।
नाम पञ्चम्यर्थ एव अत्र अपेक्षितः अस्ति। तत् कथं तद् अनुपदमेव सूत्रार्थं दृष्ट्वा भवन्तः अनुभविष्यन्ति। पदच्छेदं कुर्मः। तुन्दश्च शोकश्च तुन्दशोकौ तयोः तुन्दशोकयोः सप्तमी विभक्तेः द्विवचनान्तम्। उम्, अत्र परनिमित्तसप्तमी एषा नास्ति, उपपदनिमित्तसप्तमी एषा अस्ति। अर्थात् उक्तं खलु तत्रोपपदं सप्तमी स्थम्। नाम सप्तम्यन्तेन पदेन एतेन उपपद विषयः बोध्यते, उपपदं च बोध्यते, उपपदद्वयं बोध्यमानम् अस्ति इति भावः। अतः धातोः इत्यधिकारे सप्तम्याः उपपदार्थः इति भावः। उपपद निर्देशपरकः अर्थः इति भावः। अस्तु। परिमृजा पनुदोः परिमृजश्च आपनुद् च परि परिमृजापनुदौ तयोः परिमृजापनुदोः अस्ति षष्ठी, परन्तु व्यत्ययेन पञ्चम्यर्थे षष्ठी अस्ति। हम्म। आ, सुपिस्थः इत्यतः सुपि इत्यनुवर्तते, कर्मण्यण इत्यतः कर्मणि इत्यनुवर्तते, आतोनुपसर्गे कः इत्यतः कः इत्यनुवर्तते, धातोः प्रत्ययः परश्च एते अधिकाराश्च अत्र सम्बध्यन्ते। सूत्रार्थावलोकनीयः। तुन्दशोकयोः नाम उपपदयोः सतोः इत्यपि अध्याहारेण सूत्रार्थः योजनीयः। तुन्द इति उपपदे सति, शोक इति उपपदे सति कर्मणोः कर्मभूतौ तौ स्याताम्। यतोहि तत्र परिपूर्वकः मृद् धातुः यः पठितः अस्ति, उपसर्गपूर्वकः नुद् धातुः च यः पठितः अस्ति, तयोः सकर्मकत्वम् अस्ति इति कारणात् कर्मणोः उपपदयोः नाम तुन्द तुन्द इति कर्मत्वेन उपपदत्वम् अत्र उपपदत्वं भजते। शोक इत्यपि कर्मत्वेन उपपदत्वं भजते इति भावः। अतः तुन्दशोकयोः कर्मणोः कर्मणोः उपपदयोः सतोः एवमत्र तत्र उक्तमेव खलु कर्मणोः उपपदयोः इति सूत्रार्थे उक्तमस्ति। नाम कर्मभूतौ एतौ उपपदरूपेण यदा भवतः तदा आभ्यां काभ्यां परि उपसर्गपूर्वकं मृजधातोः अप उपसर्गपूर्वकं नुदधातोः च कः स्यात्। कः स्यात् नाम कः इति प्रत्ययः स्यात् इति अर्थः। समीचीनं। ततः अत्र वार्तिकम् अर्थनिर्णायकं वार्तिकं पठ्यते। आलस्य सुखाहरणयोरिति वक्तव्यम् इति अस्ति। सुखस्य आहरणं सुखाहरणम्। आलस्य आलस्यञ्च सुखाहरणञ्च आलस्य सुखाहरणे तयोः आलस्य सुखाहरणयोः हम्म, अर्थद्वयं वार्तिके उक्तं वर्तते। आलस्यम् इत्येकः अर्थः, सुखाहरणम् इति चापरः अर्थः। अतः सूत्रे उक्तौ यौ द्वौ विषयौ उक्तौ यौ द्वौ विषयौ ताभ्यां द्वाभ्यां विषयाभ्यां वार्तिके उक्तयोः द्वयोः अर्थयोः यथा संख्यसम्बन्धः भवति। अतः आलस्यार्थः यः वर्तते सः तुन्द उपपदे सति परि उपसर्गपूर्वक मृज धातोः कप्रत्ययसन्दर्भे सम्बध्यते। सुखाहरणार्थः यः वर्तते सः शोक इति उपपदे सति
अप उपसर्गपूर्वकात् नुद् धातोः कप् प्रत्ययसन्दर्भे सम्बध्यते इति अत्र विवेकः करणीयः। समीचीनम्। इत्येष विशेषः अर्थः वार्तिककृता दृष्टः वाङ्मये, अतः अर्थः अत्र निर्दिष्टः साक्षात्। एतस्मात् अर्थात् बहिः गत्वा अन्यस्मिन् अर्थे एतत् सूत्रस्य उदाहरणस्य प्रवृत्तिः कर्तुम् अस्माभिः नैव शक्यते। ततः तुन्दं परिमार्ष्टि इति तुन्दपरिमृजः अलसः, एतत् पश्यन्तु। प्रथमं वाक्यम् अलसः, आलस्यार्थः अस्ति। तुन्दं परिमार्ष्टि, कश्चन भवति खलु स्थूलोदरः, सम्यक् खादति, आकण्ठम् आनासिकं च सम्यक् भुक्त्वा पश्चात् तुन्दं भवति, नाम उदरं, स्थूलम् उदरं, तस्य उपरि हस्तेन परिमार्जनं करोति। परिमार्जनं नाम हस्तचालनं करोति। बृहद् बृहद् उद्गीर्णानि त्यजन् हस्ते, नाम हस्तेन तत्र उदरे चालनं करोति, उदरे हस्तचालनं करोति। अतः तादृशे अर्थे तुन्दम् इति कर्मण्युपपदे सति परि उपसर्गपूर्वकात् मृग् धातोः कप् प्रत्ययः भवति। कप् प्रत्ययः कित्, अतः लघुपदगुणः यः प्राप्यमाणः तस्य किञ्ति च इत्यनेन निषेधः भवति। तुन्दपरिमृज् तुन्दपरिमृजा विभक्तिकार्ये कृते तुन्दपरिमृजः इति रूपं सिद्ध्यति। सः अलसः। इदानीम् अनलसोऽपि तुन्दस्य परिमार्जनं कर्तुं शक्नोति खलु, तैलमर्दनादिषु अथवा स्नानादिषु अथवा सामान्यतया वा। तर्हि सः तु तुन्दपरिमृजः न भवति, सः तु अन्यः एव भवति, तुन्दपरिमार्जः भवति इति अग्रे वक्ष्यते। ततः पूर्वम् अन्यद् उदाहरणम् उपस्थापयति। किम्? शोकापनुदः सुखस्य आहर्ता इति। सुखाहरणम् इति द्वितीयः अर्थः अस्ति खलु। तर्हि शोकापनुदः, तर्हि प्रकृते अ, शोकम् अपनुदति, नाम शोकस्य अपनोदनं करोति, नाम अपाकरणं करोति। सुखस्य च आहरणम्, आहरणं नाम आनयनम्, उत्पादनं करोति यः, सः शोकानुपदः, शोकापनुदः भवति। तर्हि प्रकृते शोकम् इति उपपदे सति अप उपसर्गपूर्वकात् नुद् धातोः कप् प्रत्ययः भवति, तस्य अवशिष्यते। इति चैत्यनेन निषेधः भवति पुगन्तलघुपदस्य चैत्यनेन प्राप्यमाणस्य गुणस्य। सम्यक्। आप उपसर्गप्रयोगात् तत्र तदेव, नाम शोकस्य अपाकर्ता इति अर्थः जायते, सुखस्य च आहर्ता इति अर्थः तत्र लभ्यते। शोकः यदा अपाकृतः भवति, अपनुन्नः भवति, तदा किं जायते? सुखं खलु जायते। अतः तदेव उक्तं सुखस्य आहर्ता। आलस्य सुखाहरणयोः इत्युक्तं खलु। तर्हि शोकापनुदः कः भवति? सुखस्य आहर्ता। जीवने शोककाले कयाचित् युक्त्या, वचनेन, स्वप्रवृत्त्या वा अस्माकं शोकस्य अ, अपनोदनं, सुखस्य च आहरणं यः करोति, तादृशः शोकापनुदः यः कोऽपि भवितुमर्हति। ईश्वरः, पिता, पुत्रः, पतिः, यः कोऽपि, माता वा। अलसात् अन्यत्र तुन्दपरिमार्ज एव, तत्र तु कर्मण्यण् इत्यनेन अण् एव भविष्यति इति भावः। हम्म? मृजेर्वृद्धि इत्यनेन वृद्धिः भविष्यति, मृज इत्यत्र वर्णस्य आर् भविष्यति, तुन्दपरिमार्जः इति भविष्यति। तर्हि यः अनलसः सन्, नाम अलसः नास्ति, सामान्यतया केनचन हेतुना, केनचन प्रयोजनेन वा उदरे हस्तं चालयति, सः तु तुन्दपरिमार्जः भवति। हम्म? अपि च
यः संसारासारत्व उपदेशेन शोकम् अपनुदति सः शोकापनूदः। अत्रापि नाम केवलं शोकस्य अपनोदनमेव करोति। कर्मण्यनित्यनेन अणैव अस्ति अत्र। शोकस्य अपनोदनं कृत्वा सुखस्य अपि आहरणं करोति इति नास्ति, तथा नास्ति। सुखं तु लौकिकं भवति, आनन्दः पारमार्थिकः भवति। शरीरस्य कृते लभ्यमानं सौकर्यं अनुकूलस्थितिविशेषः सुखम् इत्युच्यते। सुखे आनन्दे च भेदः अस्ति वेदान्तिनां जगति अपि। सुखं नाम ऐहिलौकिकमेव, शरीरसम्बद्धमेव। आनन्दः नाम पारमार्थिकः। तर्हि यः कश्चन संसारासारत्व उपदेशं नाम संसारस्य असारः, संसारासारः, संसारासारस्य भावः, संसारासारत्वं, संसारासारत्वस्य उपदेशः, संसारासारत्वोपदेशः। अरे भैया, एषः संसारः किमपि नास्ति, अत्र किमपि स्वकीयं नास्ति, यत् किमपि दृश्यमानम् अस्ति तत् असारभूतमेव, मिथ्या। हम्म? एवं रीत्या उपदेशं करोति। एवं रीत्या उपदेशेन चित्ते विद्यमानः यः शोकः वर्तते तस्य अपनोदनं करोति। सः तु शोकापनोदः भवति, कर्मणि अण् तत्र भवति। तावदेव करोति सः। शोकस्य अपनोदनं कृत्वा किमपि विशेषेण सुखमपि आनयति इति नास्ति। सुखस्य आहरणमपि करोति इति सः ग्यारण्टी न ददाति। भोः, संसारस्य असारम् अवगच्छतु, एतत् सुखं यत् किमपि अवलोक्यमानम् अस्ति तत्तु क्षणिकम् अस्ति, एतेन निश्चयेन नाशं प्रति गन्तव्यमस्ति इति भावः। समीचीनम्। तर्हि एतद् सूत्रस्य अत्र उदाहरणं अ, अपि च प्रत्युदाहरणं भवति। अग्रे अत्र वार्तिकं पठिष्यते, तद् वयम् अग्रिमे पाठे पठिष्यामः। एतावान् विषयः स्पष्टश्चेत् सम्यक्, अन्यथा प्रश्नः कोऽपि अस्ति तर्हि पृच्छताम्, अन्यथा मङ्गलमुखेन अ, उपसंहरणं कुर्मः वा अन्यः। आमाचार्य। ॐ विश्वानि देव सवितर्तुरितानि परासु वा, यद्भद्रं तन्न आसु वा। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि रौद्रार्हन्ति चणैर्पुण्यैर्महर्षिभिर्हरदिवम् ओष्टुयमानोऽप्यगुणो विभुर्विजयते तराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्य अस्य अस्मत्क्रमे चतुर्विंश एष पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय पुनरुपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः, भवद्भ्यः, श्रोतृभ्यः। शुभदिनं।